टीका अस्ति तत्रादौ तावत् सामान्येन तत्त्वस्य विभागोद्देशं करोति। नाम तत्र आदौ नाम किं? तत्र मन्दारमन्दार्याम् अस्ति वक्तव्यत्वेन बुद्धिस्थानाम् उद्देश लक्षण विभाग परीक्षाणां मध्ये इत्यर्थः। तत्र कश्चन ग्रन्थः अस्ति चेत् तत्रापि एतादृश प्रमाणग्रन्थः अस्ति चेत् तत्र चत्वारः विषयाः भवन्ति। उद्देशः, लक्षणं, विभागः, परीक्षा इति। उद्देशः नाम किं? मैं तत्र तर्कपाठे निरूपितमस्ति। उद्देशः नाम नाम्ना पदार्थसङ्कीर्तनम् उद्देशः। इदम् अयं घट, इदं द्रव्यम्, अयं गुणः इत्यादि रीत्या प्रथमं पदार्थसङ्कीर्तनं यत् क्रियते तस्य उद्देशः इति नाम। प्रथमं किं क्रियते? सर्वत्र ग्रन्थेषु तत्र उद्देशः क्रियते। प्रथमं पदार्थस्य नाम्ना कीर्तनं क्रियते। उदाहरणार्थं तत्र यदि द्रव्यगुणकर्म सामान्य समाय विशेषाः सप्तपदार्थाः इति तत्र सप्तपदार्थानां प्रथमं नाम्ना संकीर्तनं क्रियते। तदनन्तरं तस्य विभागः सप्तैव इति सप्तसंख्या पदार्थाः सप्तैव सन्ति इति विभागः क्रियते। तदनन्तरं तस्य लक्षणं, द्रव्यं नाम किं, गुणः नाम किम् इत्यादिकं लक्षणं। तदनन्तरं परीक्षा, यत् लक्षणं निरूपितं तस्य समीचीन्यम् अस्ति वा, अतिव्याप्ति अव्याप्ति असंभवादि दोषाः न सन्ति वा इत्यादि परीक्षा। अत्र चत्वारः वक्तव्याः विषयाः, उद्देश, लक्षणं, विभागः, परीक्षा इति। तेषु मध्ये आदौ किं क्रियते? सामान्येन तत्त्वस्य विभागोद्देशं करोति। सामान्याकारेण तत्त्वं यदस्ति तस्य विभागः क्रियते प्रथमं। तदनन्तरम् उद्देशं नाम नाम्ना पदार्थसङ्कीर्तनं क्रियते, तस्य विभागः अपि क्रियते। सामान्येन इति किमर्थम् उक्तम् इति तत्र मन्दारमञ्जर्याम् अस्ति। अग्रे द्विविधं परतन्त्रं च इत्यादिना उद्देश तथा विभागयोः विशेषविषयकत्वात् अत्र सामान्येन विभागः तथा सामान्येन उद्देशः क्रियते। अग्रे विशेषतया द्विविधं परतन्त्रं च इत्यादिना विशेषरीत्या उद्देशस्य निरूपणं, विभागस्य निरूपणं क्रियते। तथा च तत्रापि उद्देशः, तत्रापि विभागः अस्ति, अत्रापि उद्देशः, अत्रापि विभागः इति निरूप्यते चेत् पुनरुक्तिः भवति। अतः तत्र किमुक्तम्? अत्र स्वतन्त्रं परतन्त्रं च प्रमेयं द्विविधं मतम् इति अत्र यः विभागः उद्देशः कृतः सः सामान्यविभागः, सामान्योद्देशः, विशेष उद्देशः, विशेषविभागः अग्रे क्रियते। किमर्थं? तदर्थं तत्र आदौ इत्युक्तं मन्दारमञ्जर्याम् अस्ति विशेषोद्देशविभागस्य उद्देशादि पूर्वकत्वात् अयमेव आदौ कर्तव्य इति भावेन आदौ इत्युक्तम्। विशेष उद्देश विभागः कदा क्रियते? यत् सामान्योद्देशविभागं कृत्वा तदनन्तरं विशेषविभागोद्देशः क्रियते। तदर्थम् आदौ किं कर्तव्यं? सामान्य उद्देशविभागः कर्तव्यः, तदनन्तरं विशेषोद्देशविभागः कर्तव्यः। तदर्थमेव अत्र आदौ इत्युक्तम्। तथा च आदौ इति किमर्थम् उक्तम्? आदौ एव सामान्येन उद्देशविभागः कर्तव्यः, तदनन्तरमेव विशेषेण उद्देशविभागः कर्तव्यः। तदर्थम् इत्र आदौ इत्युक्तम्। न्यूनतापि नास्ति। किमर्थं? सामान्य उद्देशविभागं कृत्वा विशेष उद्देशविभागं न क्रियते चेत् तर्हि न्यूनता, परन्तु अत्र सामान्येन उद्देशविभागः क्रियते, तदेव अग्रे विशेषेण उद्देशविभागः क्रियते इति कारणेन तत्र न्यूनतापि नास्ति इति तावत् इति पदेन सूचितम्। न च न्यूनता विशेष उद्देशविभागस्यापि करिष्यमाणत्वात् इति भावेन तावत् इत्युक्तम्। तत्र इति पदस्य कृत्यं किमिति ज्ञातम्, आदौ इति किमर्थम् उक्तम् इति ज्ञातं, तावत् इति किमर्थम् उक्तम् इति ज्ञातं, सामान्येन इति किमर्थम् इति उक्तम् इति ज्ञातम्। तदनन्तरं विभागोद्देशम् इति समाहारद्वन्द्वः। विभागोद्देशम् इति पदमस्ति खलु, सः कस्मिन् समासे अस्ति? समाहारद्वन्द्वः। नाम विभागानाम् उद्देशानां समाहारः विभागोद्देशम्। यथा तत्र पञ्चानां वटानां समाहारः पञ्चवटी इति भवति खलु, तदेव अत्र विभागानाम् उद्देशानां समाहारः विभागोद्देशम् इति समाहारद्वन्द्वः।
तत्र किं क्रियते विभागः अपि क्रियते उद्देशः अपि क्रियते अत्र तद् उद्देशः नाम किं नाम्ना पदार्थसङ्कीर्तनं सामान्येन उद्देशः तत्त्वविवेकस्य श्लोकं किमस्ति श्लोकः किमस्ति स्वतन्त्रं परतन्त्रं च प्रमेयं द्विविधं मतं प्रमेयम् इति सामान्येन उद्देशः नाम्ना पदार्थसङ्कीर्तनं प्रमेयम् इति सामान्येन उद्देशः प्रमेयम् इति सामान्येन तत्र नाम्ना पद सङ्कीर्तनं कृतं सामान्येन उद्देशः प्रमेयम् इति पदेन कृतं तदनन्तरं विभागः किमिति द्विविधम् इति विभागः कृतः द्विविधं किं द्विविधं प्रमेयं किम् इति तत्र अग्रे निरूपितं स्वतन्त्रं परतन्त्रं च इत्यादिना तत्र तस्य द्वैविध्यं प्रदर्शितम् अत्र तथा च तत्र किमभूत् तत्र तथा च समाहारद्वन्द्वः कृतः खलु तत्र किमर्थम् इति चेत् क्रियते चेत् तत् किं भवति द्वन्द्वैकवद्भावं नपुंसकत्वं च आश्रितं समाहारद्वन्द्वः यदा क्रियते तदा एकवद्भावः भवति तदा नपुंसकत्वं च भवति तदर्थं तत्र किम् उक्तं विभागोद्देशम् इति उक्तम् अस्तु सरि अत्र ग्रन्थगौरवस्य विभागोद्देशः इति तृतीया समासः अपि कर्तुं शक्यते तदनन्तरं किं भवति प्रमेयम् इति अनुवादं कृत्वा प्रमेयात् अस्मिन् पक्षे प्रमेयम् इत्यनूद्य अवशिष्टेन विभागपूर्वकम् उद्देशः इति द्रष्टव्यम् प्रमेयम् इति अनुवादं कृत्वा तदनन्तरं स्वतन्त्रम् अस्वतन्त्रम् इति द्विविधं मतम् इति तदनन्तरम् अनुवादः प्रमेयः इति अनुवादः विभागेन स्वतन्त्रम् अस्वतन्त्रम् इति विभागं कृत्वा तत्र प्रमेयम् इति अनुवाद किं क्रियते पदार्थसङ्कीर्तनं क्रियते इति अस्तु तर्हि तत्र आदौ तावत् सामान्येन तत्त्वस्य विभागोद्देशं करोति स्वतन्त्रं परतन्त्रं च प्रमेयं द्विविधं मतं तथा च द्विविधं प्रमेयं वर्तते किम् इति स्वतन्त्रं परतन्त्रम् इति द्विविधं प्रमेयं वर्तते इति ज्ञातम्